श्रीमद् वाल्मीकिरामायणम् अयोध्याकाण्डं पञ्चचत्वारिंशः सर्गः। नगरगमनाय बहुशः ग्रार्थ्यमाना अपि रामविरहम् असहमानाः पौरा न विरेमुस्तदा ससीतालक्ष्मणो रामा रथात् अवतीर्य पद्भ्याम् एव अक्रमीत् पौरास्तं निवर्तयितुं सुतरां प्रायतं। तथापि स पितृनिदेशमेव अनुससारातौ क्रममानास्ते परिणतेऽग्नि तमसातीरम् आसेदुः। अनुरक्ता महात्मानं रामं सत्यपराक्रमम् अनुजग्मुः प्रयान्तं तं वनवासाय मानवाः। निवर्तितेतीव बलात् सुहृद्धर्मेण राजनी नैव ते सन्न्यवर्तन्त रामस्यानुगता रथम्। अयोध्यानिलयानां हि पुरुषाणां महायशाः बभूव गुणसम्पन्नः पूर्णचन्द्रैव प्रियः। स चाभ्यमानकाकुत्स्थाभिः प्रकृतिभिस्तथा तदा कुर्वाणः पितरं सत्यं वनमेवान्वपद्यत। अवेक्षमानः स स्नेहं चक्षुषा प्रतिभन्निव उवाच रामः स स्नेहं ताः प्रजा स्वाः प्रजा इव या प्रीतिर्बहुमानश्च मत्ययोध्यानिवासिनां मत्प्रियार्थं विशेषेण भरते सा विधीयताम्। स हि कल्याणाचारित्र कैकेय्यानन्दवर्धनः करिष्यति यथावद्भ प्रियाणि च हितानि च। ज्ञानवृद्धो वयो बालो भृदुर्वीर्यगुणान्वितः अनुरूपः सवो स भर्ता भविष्यति भयापहः। हि राजगुणैर्युक्तो युवराजः समीक्षितः अपि चापि मया शिष्टैः कार्यं वो भर्तृशासनं न सन्तप्येद्यथार्चासौ वनवासं गते मयि। महाराजस्तथा कार्यो मम प्रिया चिकीर्षया यथा यथा दाशरथिर् धर्ममेवाश्रितो भवेत् तथा तथा प्रकृतयो रामं पतिमकामयन्। बाष्पेण पिहितं दीनं रामः सौमित्रिणा सह चकर्षेव गुणैर्बद्धं जनं पुरनिवासिनं। ते द्विजास्त्रिविधं वृद्धा ज्ञानेन वसौजसा वयः प्रकम्पशिरसो दूरात् उचिरिदं वचः। वहन्तो जवना रामं भो जात्यास्तु रङ्गमाः। निवर्तध्वं न गन्तव्यं हिता भवत भर्तरि कर्णवन्ति हि भूतानि विशेषेण तुरङ्गमाः। यूयं तस्मान्निवर्तध्वं याचनां प्रति वेदिताः। धर्मतस्य विशुद्धात्मा वीरशुभदृढव्रतः उपवाह्यस्तु वो भर्ता नापवाह्यः पुराध्वनम्। प्रलापांस्तान् वृद्धान् प्रलपतो द्विजान् अवेक्ष्य सहसा रामो रथादवदतारः। पद्भ्यामेव जगामाथ ससीतः सह लक्ष्मणः। सन्निकृष्टपदन्यासो रामो वनपरायणः। द्विजातीन् हि पदातीन्स्तान् रामश्चारित्रवत्सलः। न शशाक घृणाचक्षुः परिमोक्तुं रथेन सह। गच्छन्तमेव तं दृष्ट्वा रामं सम्भ्रान्तमानसाः। ऊचुः परमसन्तप्ता रामं वाक्यमिदं द्विजाः।
ब्राह्मण्यं कृत्स्न कृत्स्नमेतत्त्वां ब्राह्मण्यमनुगच्छति द्विजन् कन्धादिरूढा त्वाम् अग्नयो अप्यनुयान्त्वमि वाजपेयसमुत्तानि क्षत्राण्येतानि पश्य नः पृष्ठतोऽनुप्रयातानि मेधानि व जलात्यये अनवाप्तातपत्रस्य रश्मिसन्तापितस्य ते येभिश्चायं करिष्यामस्वैश्चत्रैर् वाजपेयकैः याहिनस्त सततं बुद्धिर्वेदमन्त्रानुसारिणि त्वत्कृते सा कृता वत्स वनवासानुसारिणि हृदये त्ववा तिष्ठन्ते वेदा येनः परं धनं वत्स्यन्त्यपि गृहीष्वेव दाराश्चारित्ररक्षिताः पुनर्न निश्चयः कार्यस् वद्गतौ सकृता मतिः त्वयि धर्मव्यपेक्षे तु किं स्यात् धर्मपथे स्थितं याचितो नो निवर्तस्व हंसशुक्लशिरोरुहैः शिरोभिर्निभृताचार महीपतनं पांशुलैः बहूनां वितता यज्ञा द्विजानां य इहागताः तेषां समाप्तिरायत्ता तव वत्स निवर्तने भक्तिमन्तीह भूतानि जङ्गमाजङ्गमानि च याचमानेषु तेषु त्वं भक्तिं भक्तेषु दर्शय अनुगन्तुम् अशक्तास्त्वम् अशक्तास्त्वां मूलैरुद्धत वेगिनः उन्नता वायुवेगेन विक्रोशन्तीव पादपाः निश्चेष्टाः आहारसञ्चारा वृक्षैकस्थाननिश्चिताः पक्षिणोऽपि प्रयाचन्ते सर्वभूतानुकम्पनम् एवं विक्रोशतां तेषां द्विजातीनां निवर्तने ददृशे तमसा तत्र वारयन्तीव राघवम् ततः सुमन्त्रोऽपि रताद्विमुच्य शान्तान् ततः सुमन्त्रोऽपि रतान् विमुच्य शान्तान् हयान् सम्परिवर्त्य शीघ्रं पीतोदकां स्तोय परिप्लुताङ्गान् अचारयद्वै तमसाद्विदूरे इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे पञ्चचत्वारिंशः सर्गः।